ओम श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। ओम श्री कृष्णाय परमात्मने नमः। ओम श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। कर्मयोगः। कर्मयोगः। न हि कश्चित् न हि कश्चित् three times you can. Three times. न हि कश्चित् न हि कश्चित् न हि कश्चित् क्षणमपि क्षण क्षण क्ष क्षण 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 क्षणमपि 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 न हि कश्चित् क्षणमपि three times. न हि कश्चित् क्षणमपि न हि कश्चित् क्षणमपि न हि कश्चित् क्षणमपि जातु तिष्ठत्य जातु तिष्ठत्य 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 जातु तिष्ठत्य जातु तिष्ठत्य जातु कर्मकृत् कर्मकत् कर्मकृत् कर्मकत् कर्मकृत् कृत्. कर्मकृत् Very good. Okay. जातु तिष्ठत्य जातु तिष्ठत्य कर्मकृत् कर्मकृत् जातु तिष्ठत्य कर्मकृत् जातु तिष्ठत्य कर्मकृत् जातु तिष्ठत्य कर्मकृत्. जातु तिष्ठत्य कर्मकृत् Very good. Three times can you tell? Yes ma. जातु तिष्ठत्य कर्मकृत् जातु तिष्ठत्य कर्मकृत् जातु तिष्ठत्य कर्मकृत् कार्यते. Okay, we will say the entire line and then okay. न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्. न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् Three times. न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते कार्यते ह्यवशः कर्म. ह्यवशः कर्म Very good. कार्यते ह्यवशः कर्म. कार्यते ह्यवशः कर्म Three times. कार्यते ह्यवशः कर्म. कार्यते ह्यवशः कर्म कार्यते ह्यवशः कर्म कार्यते ह्यवशः कर्म सर्वः सर्वः प्रकृतिजैर्गुणैः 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 गुणैः Ana sound should come in the end. Okay. प्रकृतिजैर्गुणैः प्रकृतिजैर्गुणैः प्रकृतिर is not there. Okay. प्रकृतिजैर्गुणैः
प्रकृतिर्जैर्गुणैः Prakriti Jair Gunai. प्रकृतिजैर्गुणैः Very good. Can you practice 3 times this one? yes ma'am प्रकृतिजैर्गुणैः प्रकृतिजैर्गुणैः Very good. Sarvah Prakriti Jair Gunai. सर्वः प्रकृतिजैर्गुणैः 3 times. सर्वः प्रकृतिजैर्गुणैः सर्वः प्रकृतिजैर्गुणैः सर्वः प्रकृतिजैर्गुणैः Karyate Yavashah Karma. कार्यते ह्यवशः कर्म Sarvah Prakriti Jair Gunai. सर्वः प्रकृतिजैर्गुणैः Karyate Yavashah Karma. Sarvah Prakriti Jair Gunai. कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः Okay. Can you tell 3 times? Karyate Yavashah Karma. Sarvah Prakriti Jair Gunai. कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः Very good. Okay. नहि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः 3 times. न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः Very good. Another 2 times. न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः One more time you tell, no? yes ma'am न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् तिष्ठति not तिष्ठ yes ma'am जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः Very good. Okay. Hari Om. That's it. Hari Practice well. thank you Now